ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्र प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्र प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महि सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महि सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्र प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्र प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ त्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्र प्रचोदयात् ॐ अत्रिपुत्राय विद्महि सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महि सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्र प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महि सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महि सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्र प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्र ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महि सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महि सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्र प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्र प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्र प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्र प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरुद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महि सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ अत्रिपुत्राय विद्महि सागरोद्भव ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्र प्रचोदयात् ॐ अत्रिपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात् ॐ मातृपुत्राय विद्महे सागरोद्भवाय धीमहि तन्नो चन्द्रप्रचोदयात्